अथ श्रीमहाभारते विराटपर्वणि वैवाहिकपर्वणि सप्तषष्ठितमोऽध्यायः। विराट उवाच, किमर्थं पाण्डवश्रेष्ठ भार्यां दुहितरं मम प्रतिगृहीतुं नेमां त्वं मया दत्तामिहेच्छसि। अर्जुन उवाच, अन्तःपुरेऽहमुषितस्सदा पश्यन् सुतं तव रहस्यञ्च प्रकाशञ्च विश्वस्तापितृवन्मयि। प्रियो बहुमतश्चाहन् नर्तको गीतकोविदः आचार्यवच्च मान्नित्यम् मन्यते दुहिता तव वयस्थयातया राजन् सह संवत्सरोषितः। अतिशङ्का भवेत्स्थाने तव लोकस्य चाबिभो तस्मान्निमन्त्रये त्वाहन् दुहितुः पृथिवीपते। शुद्धो जितेन्द्रियो दान्तस्तस्याशुद्धिः कृता मया स्नुषाया दुहितुर्वापि पुत्रे चात्मनि वा पुनः। अत्र शङ्कान्न पश्यामि तेन शुद्धिर्भविष्यति। अभिषङ्गादहं भीतो मिथ्याचारात् परन्तप। स्नुषार्थमुत्तरां राजन् प्रतिगृह्णामि ते सुतां। स्वस्त्रियो वासुदेवस्य साक्षाद्देवशिशुर्यथा दयितश्चक्रहस्तस्य बाल एवास्त्रविदः। अभिमन्युर्महाबाहुः पुत्रो मम विशम्पते जामाता तव युक्तो वै भर्ता च दुहितुस्तव। विराट उवाच, उपपन्नं कुरु श्रेष्ठये कुन्तीपुत्रे धनञ्जये। य एवं धर्मनित्यश्च जातज्ञानश्च पाण्डवः यत्कृतं मन्यसे पार्थ क्रियतां तदनन्तरं सर्वे कामाः संवृद्धा मे सम्बन्धीयस्य मेऽर्जुनः। वैशम्पायन उवाच, एवं ब्रुवति राजेन्द्रे कुन्तीपुत्रो युधिष्ठिरः। अन्वजानात् स संयोगं समये मत्स्य पार्थयोः। ततो मित्रेषु सर्वेषु वासुदेवे च भारत प्रेषयामास कौन्तेयो विराटश्च महीपतिः। ततस्त्रयोदशे वर्षे निवृत्ते पञ्च पाण्डवाः उपप्लव्ये विराटस्य समपद्यन्त सर्वशः। तस्मिन् वसंश्च बीभत्सुर् आनाय जनार्दनम् आनर्तेभ्योऽपि दाशार्हान् अभिमन्युञ्च पाण्डवः। काशीराजश्च शैभ्यश्च प्रीयमाणौ युधिष्ठिरे अक्षौहिणीभ्यां सहिता वागतौ पृथिवीपते। अक्षौहिण्या च तेजस्वी यज्ञसेनो महाबलः। द्रौपद्यश्च सुता वीराश् शिखण्डे चापराजितः। दृष्टद्युम्नश्च दुर्धर्षस् सर्वशस्त्रभृतां वरः।
समस्ताक्षौहिणी पाला यज्वानो भूरिदक्षिणाः सर्वे शस्त्रास्त्रसम्पन्नाः सर्वे शूरास्तनुर् सर्वेशूरास्तनुत्यजः तानागतानभिप्रेक्ष्य मत्स्यो धर्मभृतं वरः प्रीतो भवद्दुहितरं दत्त्वा तामभिमन्यवे ततः प्रत्युपयातेषु पार्थिवेषु ततस्ततः प्रीतो भवद्दुहितरं दत्त्वा तामभिमन्यवे ततः प्रत्युपयातेषु पार्थिवेषु ततस्ततः तत्रागमद्वासुदेवो वनमालीहलायुधः कृतवर्मा च हार्दिक्यो ययुधानश्च सात्यकिः अनादृष्टिस्तथा क्रूरस्सम्भो निषथ एव च अनादृष्टिस्तथा क्रूरस्सम्भो निषथ एव च अभिमन्युमुपादाय सह मात्रा परन्तपाः इन्द्रसेनादयश्चैव रथैस्तैः सुसमाहितैः आययुः सहिताः सर्वे परिसंवत्सरोषिताः दशनागसहस्राणि हयानाञ्च दशायुतम् रथानामर्बुदं पूर्णं निखर्वञ्च पदातिनां वृष्ण्यन्धकाश्च बहवो भोजाश्च परमौजसः अन्वयुर्वृष्णिश्चार्दूलं वासुदेवं महाद्युतिं बर्हन्ददौ कृष्णः पांडवानां महात्मनां श्रियो रत्नानि वासांसि पृथक् पृथगनेकषः पृथक् पृथगनेकषः ततो विवाहो विधिवत् ववृते मत्स्यपार्थयोः ततः शङ्खाश्च वैर्यश्च गोमुखाडम्बरास्तथा पार्थैः संयुज्यमानस्य निदुर्मत्स्यस्य विश्वनि उच्चावच्चान्मृगान् जघ्नुर्मेध्यांश्च शतशः पशून् सुरामैरेयपानानि प्रभूतान्यभ्यहारयन् गायनाख्यानशीलाश्च नटा वैतालिकास्तथा स्तुवन्तस्तानुपातिष्ठन् सूताश्च सह माघधैः माघधैः सुदेष्णाञ्च पुरस्कृत्य मत्स्यानां च वरस्त्रियः आजग्मश्चारु सर्वाङ्ग्यः सुमृष्टमणिकुण्डलाः वर्णोपपन्नस्तानार्यो रूपवत्यस्वलङ्कृताः सर्वश्चाभ्यभवत्कृष्ण रूपेण यशसा श्रिया परिवार्योत्तरान्तास्तु राजपुत्रीमलङ्कृतां सुतामिव महेन्द्रस्य पुरस्कृत्योपतस्थिते तां प्रत्यगृह्णात् कौन्तेयः सुतस्यार्थे धनञ्जयः
सौभद्रस्यानवद्यांगी विराटतनयांतदा तत्रातिष्ठन् महाराजो रूपमिन्द्रस्य धारयन् स्नुषान्तां प्रति जग्राह कुन्तीपुत्रो युधिष्ठिरः प्रतिगृह्य च तां पार्थः पुरस्कृत्य जनार्दनं विवाहं कारयामास सौभद्रस्य महात्मनः तस्मै सप्तसहस्राणि हयानां वातरंहसान् द्वे च नागशते मुख्ये प्रदात् बहुधनन्तदा कृते विवाहेतु तदा धर्मपुत्रो युधिष्ठिरः ब्राह्मणेभ्यो ददौ वित्तं यदुपाहरदच्युतः गोसहस्राणि रत्नानि वस्त्राणि विविधानि च भूषणानि च मुख्यानि यानानि शयनानि च तन्महोत्सवसङ्काशं हृष्टपुष्टजनावृतं नगरं मत्स्यराजस्य शुशुभे भरतर्षभ इति श्रीमहाभारते विराटपर्वणि वैवाहिकपर्वणि सप्तषष्ठितमोऽध्यायः समाप्तम्। वैवाहिकपर्व विराटपर्व समाप्त।